सर्वे जानन्ति खलु यः देवीं भक्त्या पूजयति सः अनुग्रहं प्राप्नोति। किन्तु किं किं प्राप्तुं कां पूजयामः इति जानन्ति वा? इदानीं षष्ठकक्षायाः गार्गिगणस्य बालाः वदन्तः सन्ति काः काः लक्ष्म्याः सन्ति तासां नामानि कानि इति। ನೋಡೋಣ ಅಷ್ಟಲಕ್ಷ್ಮಿಯರ ವೈಭವವನ್ನ. प्रदायिनि मंजुळ भाषिनि वेदन
नृत्ये भागं गृहीतवन्तः लक्ष्म्याः धृति, अवनी, श्रीसुधा, संपदा, विशाखा, श्रीरत्न, श्रुति, लक्ष्य